पार्श्वेश्वराय नमः। स्नानं जलं समर्पयामि। बस पया स्नान दूध से स्नान कराइए। ले भैया। ओम हरि ओम पयावदिभ्यां पयो खदीको दिव्यंतरिक्षे पयोत्था पयोतै प्रदिशा शन्तु मह्यम्। ओम सकल सदाशिव शिव परिवाराय नमः। भगवते साम सदाशिवाय नमः। पया स्नानं समर्पयामि। पया स्नानं शुद्धोदक जलं शुद्ध जल। ओम हरि ओम आपोहिष्ठामयो भुवस्तान पूजेत दानवहेणाय चक्षसे दधि स्नान। इसके बाद दही से दधि स्नान, दही से स्नान कराइए। ओम हरि ओम पयरस्तो समुद्भूतं मधुरालं शशिप्रभां दध्यानीतं मया देव आसनार्थं प्रतिगृह्यतां। भगवते साम सदाशिवाय नमः। दधि स्नानं समर्पयामि। दधि स्नानं ते शुद्धोदकनानीयं जलं शुद्ध जल। ओम हरि ओम मातमातगा सर्वभूता समृतं मृगदा जिम्मा पदोदासिग्रे भाजप्य नारायण्या गम्यस्तदे घृत स्नान। इसके बाद घी से स्नान कराएं। ओम हरि ओम ओम घृतं घृतपावानः पिबतं बाधं बाधं पावानः पिबतान्तरस्य हविरसे स्वाद्विषः प्रतिश अद्विषप्रतिश उद्विषो दिग्भ्यः स्वाहा। शुद्धोदकनानीयं जलं शुद्ध जल। ओम धर्मा अरंगमायो जिन्वता आपोजन यथा यचनः भगवते साम सदाशिवाय नमः। शुद्धोदकनानीयं जलं समर्पयामि। मधु स्नान, मधु से स्नान कराइए। ओम हरि ओम ओम मधुवातारितायते मधुकरं सिन्धवः मधुवीना सन्तो गतिः मधुनुतो कुसोमन्तो शिवगुं यजः मधुदेवरत्नः पिता मधुधरः पिता मधुमानो मधुमतिर्धुमा अथ सूर्यमादीर्घावो भवन्तु नः। मधुस्नानं मधुस्नानन्ते शुद्धोदकनानीयं जलं शुद्ध जल। ओम इममे वरुणसोद्धीयमाप्याय चामितया पामासुराचके शुद्धोदकनानीयं जलं समर्पयामि। शर्करा स्नानं, शक्कर से स्नान कराइए। ओम हरि ओम ओम अवागुं रसमतसगुं चौर्ये संदगुं समाहितं अवागुं रसस्तयो रसस्तम्भो ग्रहणां तुपया गृहीतो चीन्द्रायतादिष्टं ग्रहणं मे कृते योनिरिन्द्रायतादिष्टतमं वा। शुद्ध जल। सुपरिवाराय नमः। शुद्धोदकनानीयं जलं। ओम सन्नो देवीरभिष्टया आपो भवन्ति पीतये संयोरभिस्रवन्तु नः। पंचामृत स्नान, बस पंचामृत। ओम हरि ओम पयोदधिकृतं चैव मधुशर्करयायुतं पंचामृतं मया नीतं स्नानार्थं प्रतिगृह्यताम्।